कवित्वदायक सरस्वतीस्तोत्रं विनिपि बालसुब्रह्मण्यं कलवलपल्लि शारदासनसंयुक्तां वन्दे कविताप्रियां सरस्वत्यै नमस्तुभ्यम् वरदे ज्ञानरूपिणी कला निधिं कवित्वस्य देहि मे सुभदायिनी सारदे सारदे दे देवी सुश्वेतां व्यासने प्रिये सुभ्रवर्णे सदात्वं च हृदि चिन्तयाम्यहं वीणानिनादमधुरे वीणा पुस्तकधारिणी कवित्वं देहि मे माता पतामि तव पातयोः यदनुगृहतो शेष कवितावारितिः सदा भवेत् सम्प्राप्तसिद्धिर्मे तस्यैतुभ्यं नमो नमः काव्यविद्याप्रकाशार्थम् नमामि विधिवल्लभे विद्यां देहि कवीशानि मातरर्चन्ति कां शुभाम् इति यः सौतितां नित्यं सरसां सुकविप्रियां कवित्वं समवाप्नोति यशः प्राप्नोति जीवने यश प्राप्नोति जीवने